गोविंद अथ भगवतो महापुरुषस्य महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्री श्वेतवराहकल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखंडे शकाब्दे मेरोः दक्षिणे पार्श्वे आदिवराह क्षेत्रे वेंकटाचले कल्याणमंडपे भगवत भागवत आचार्याणां सन्निधौ एवं गुण विशेषण विशिष्टायां अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियः पतेः पुरुषोत्तमस्य श्रीमते अखिलांडकोटि ब्रह्मांड नायकस्य श्रीभू नीला समेत श्री श्रीनिवास स्वामिनः वैवाहिक कल्याण महोत्सव कर्मांगम अस्य यजमानस्य అందరూ మీ గోత్రాన్ని మనసులో స్మరించండి. మీ పేరుని, మీ ధర్మపత్ని పేరుని, మీ పిల్లల పేర్లని, మీ కుటుంబ సభ్యుల పేర్లని అందరూ మనసులో స్మరించి స్వామివారిని మనసారా ప్రార్థించండి. అందరూ చెప్పండి. మమ సహ కుటుంబస్య సబాంధవస్య సపరివారస్య క్షేమస్థైర్య ధైర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వ అనుకూల సిద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామినః వైవాహిక కళ్యాణ మహోత్సవం శ్రీ వైఖానస భగవచ్ఛాస్త్ర మార్గేణ ఆచార్యముఖేన అహం కారయిష్యే సర్వం శ్రీ శ్రీనివాస అర్పణమస్తు.
नमस्सदसे नमस्सदसस्पतये नमस्सखीनां पुरोगानां चक्षुषे नमो दिवे नमः पृथिव्ये सप्रदभां मे गोपाय चेतसभ्याः सभासदः तानिन्द्रियामदक्वर सर्वमायुरुपासतां सर्वेभ्यः श्री वैष्णवेभ्यो नमः सर्वेभ्यः श्री महाभागवतेभ्यो नमः। इदं ब्रह्म पुनीमहे ब्रह्मा पुनातु श्रीवेंकटेशमति सुंदर मोहनांगं श्रीभूमिकान्तमरविन्दतलायताक्षं प्राणप्रिया परम पंकज कंभुकंठं ब्रह्मेश वंद्य वरदम अमृतं भजामि भृग्वत्रिकस्य मरीच मध्ये स्थित्वासने कुसुमये समुदीरयन्तं श्रीशास्त्रसारमखिलं विखणो मुनीन्द्रं भूयो नमामि भुवनैकगुरुं प्रसन्नं श्रीमते विकनसे नमः भृगुमरीच अत्रिकस्य वेभ्यो नमः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्यद्वरदवक्त्राद्याः पारिषत्याः परश्यदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये स्रौतस्मार्तादिकं कर्मनिखिलं येन सूत्रितं तस्मै समस्तवेदार्थविदे विघनसे नमः सूत्राणामन्यक्लुप्तानां नेत्रं यच्चस्तडे कृतं सूत्रं वैखान संबंधे भगवत्कर्मसूचकम् ओं भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतानुगृहीतो भगवतानुध्यातो भगवन्ध्यात्वा भगवत्कर्म करिष्यामि तद्भगवान् अनुमन्यतां प्राणानायम्या। अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य परव्यूह विभव अन्तर्यामि अर्चावतार स्वरूपस्य श्री भूनिलासमेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाख्यन्त्यकर्मणि स्तण्डिलपरिधिपरिस्तरण सर्वोपकरण सुत्यर्थं सर्वत्र प्रोक्षणार्थं शुद्धि पुण्याहवाचनाख्यं कर्मकरिच्चन्नादो निर्विघ्नेन परिसमा आवाप्यर्थं विश्वक्सेन आराधनाख्यन्त्यकर्मणि तरङ्गकरकाराधनं करिष्ये। ओं धारासु तप्तशिरमानशेषु तरत्तरिच्च परिपूरितेषु अपोभिगृह्णन् प्रतिपादयिष्ये कृणोमि दत्तागं सुतरगं सुधर्मा इदमावश्यमा शिवतमा शान्ता शान्तरमा शुभा शुभतमा पूता पुतरमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः ये ते शतं वर्णये सहस्रं यज्ञया पाशावितरा पुरुत्रा तेभ्यो न इन्द्रस्य विदोत विष्णुर्विश्वे देवामञ्जन्त भरतस्वस्य अस्मिन् कुम्भे वरुणमावाहयामि प्रजेतसमावाहयामि रक्तामृतमावाहयामि यादस्पतिमावाहयामि वरुणाय नमः आसनं समर्पयामि वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि वरुणाय नमः प्रचेतसे नमः रक्ताम्बरधराय नमः यातस्पतये नमः पुष्पाणि समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि सुधीश्वराय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् वरुणाय नमः सर्वोपचारान् समर्पयामि आदौ निर्विघ्नेन परिसमा आवाप्यर्थं विश्वक्सेनाराधनं करिष्ये। विश्वक्सेनं चतुर्बाहुं सिंहचक्रसमन्वितं जगापतिं शृङ्गकेतं सुपुष्परथवाहनं पूर्वाषाढोद्भवं देवं दक्षिणामकमर्चयेत् आग्नेयुगस्मादजामहे त्वा विश्वेशदात्मं हितो न शम्भो वैराजन्ते धनसत्तां प्रेष्यामि देशो विबधानामनादर्यामि सस्तान्दनिदां दधात् पद्माकारमण्डले बुम्बुः विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि नित्यानुवायनमावाहयामि तद्दक्षिणे सूत्रपतिमावाहयामि वामे जगामावाहयामि सूत्रपतिर्गा समेत श्री विश्वक्सेनाय नमः आसनं समर्पयामि विश्वक्सेनाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि विश्वक्सेनाय नमः शान्ताय नमः हराय नमः अमिताय नमः नित्यानुवायने नमः सूत्रपत्यै नमः जिगाय नमः पुष्पाणि समर्पयामि सूत्रपतिर्गा समेत श्री विश्वक्सेनाय नमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि। विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणः तस्माद्नान्यमुपासीत कर्मणां विघ्नशान्तये आरम्भे कर्मणां पुष्टिं विज्ञानां प्रसमाप्तिना कुर्यात् सपरिवारस्य विश्वक्सेनस्य पूजनं भवद्भिरनुज्ञातः सुपुण्यं पुण्याहं वाचयिष्ये वाच्यतां सुपुण्याहं करोमि कुरुष्व स्वस्ति सुप्रोक्षितम् अस्तु प्रजापति प्रजदां प्रजदां प्रजापतिः शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु नीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु नीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु नीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि। अतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा न दधे पदं समूढमस्य भागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यति गतो व्रतानि पस्पशे इन्द्रस्य यज्ञस्सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिमेव चक्षुरातनं तद्विप्रासोऽपि पञ्चमोजाग्रभागं सस्समिन्धरे विष्णोर्यत्परमं पदं द्रविणोदाद्रविणसस्वरस्य द्रविणोदासनरस्य प्रियं सते द्रविणोदा वीरवते मिषन्नो द्रविणोधारा आसते दीर्घमायुः यत्पुण्यं नक्षत्रं तत्पट्
कुर्वेदोपव्यशं यदा वै सूर्यमुदेति अथ नक्षत्रं नयति यावत् तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावत् कृवेत यत्कारी स्यात् पुण्याः एव कृते ओम भूः भूर्भुवस्वरं श्री भगवदाग्नया भगवत्किङ्कररूपं श्रीमन्नारायण प्रीत्यर्थमस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्री भूनिरासमेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यञ्चकर्मणि सर्वत्र प्रोक्षणार्थं पुण्याहं भ्रमन्त पुण्याहङ्कर्मणोऽस्तु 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 स्वस्ति न इन्द्रो वृद्धश्रमा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो हरिष्ठनेमि स्वस्ति नो बृहस्पतिर्दधात् पूर्वोक्तकर्मणि पुण्याहं स्वस्तिं भ्रमन्तो कर्मणि स्वस्ति कर्मणि स्वस्ति कर्मणि स्वस्ति हृद्यास्म हव्यैर्नमसोपसत्या मित्रं देवं मित्रधेयन्नो अस्तु अनुराधानभिजा वर्धयन्तः सुतञ्जीवेम समीराः पूर्वोक्तकर्मणि पुण्याहं वृद्धिं भ्रमन्तो कर्मर्ध्यतां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोषिष्टामयो भवस्तानपूर्जे तथातन महेरणाय चक्षसे योपश्यपतमोरसस्तस्य भाजयते हनः उचतीर्ममादरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा आपो जनयथा जनः हिरण्यवर्णाशुचयः पावकायाशु जातः कस्य भोजाश्विन्द्रः पवमानस्सुवर्जनः पवित्रेण विचर्षणिः यः पोतासपुनातमा पुनन्तमा देवजनाः पुनन्तमनमोधया पुनन्त विश्व आजवः जातवेदः पवित्रवदे पवित्रेण पराहिमा शुक्रेण देवदेत्यते अग्ने कृत्वा क्रतु कुम्रणे यत्ते पवित्रमर्चिषे अग्ने वितरवन्तरा ब्रह्मदेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवे पुनते देव्यागात् यस्ये भक्मे स्तनवो वीतपृष्ठाः तजामदन्तस्तमार्त्येषु वयग्स्यामपतयोरयीनां वैश्वानरो रश्मिभिर्मा पुनात् वातः प्राणेनेषु नोमयो भूः द्यावा पृथिवी पयसापयोभिः अर्धावनी जिग्निजे मापनीतां बृहद्भिः सवितस्त्रुभिः वरशिष्टैर्देवमन्मभिः अग्निरक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यं कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानी रथ्येति ऋषिभिः संहृतगं रसं सर्वगं सपूतमस्यादि सुतिनं मातरिष्मणा पावमानीर्यो अध्येति ऋषिभिः संहृतगं रसं तस्मै सरस्वती तुहे क्षीरगं सर्पिरमधूदकं पावमानी स्वस्तिगणीः सुदुःखाहि पयस्वतीः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतकं हितं पावमानीर्तिशन्तनः यमल्लोकमथो अमुं कामान् समर्थयन्तनः देवैर्देवैः समाभृताः पावमानी स्वस्तिगणीः सुदुःखाहि घृतश्चितः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पापमान्यः पुनन्तम प्राजापत्यं पवित्रं शतोद्यामकं हिरण्मयं तेन ब्रह्मविदोमयं भूतं ब्रह्म मुनीमहे इन्द्रस्य नीति सहमा पुनात् सोमस्वस्त्यावरणः समीच्या यमो राजा प्रवृणाभिपुनातुमा जातवेदा मूर्चकिन्त्या पुनात् तच्छंयो रावृणीमहे गादिं यज्ञाय गादिं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषणं शन्नो अस्तुद्वदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः प्रात्यान्दिशि देवार्त्वजो मार्जगिन्तान् दक्षिणायान्दिशि मासाः पितरो मार्जगिन्तां प्रतीत्यान्दिशि ग्रहाः पशवो मार्जगिन्ताम् उदेत्यान्दिस्यापमोषधयो वनस्पतयो मार्जगिन्ताम् ऊर्ध्वायान्दिशि दिग्नः संवत्सरो यज्ञपतिर्मार्जगिन्ताम् मदोधराधरेर्नागेभ्यो मार्जगिन्ताम् अनोरणीयान् महतो महीयान् आत्मा गुहायां निहितोऽस्य दन्तोः तमकृतं पश्यति वेतशोको धातुप्रसादान् महिमानमीशम् सप्त प्राणा प्रभवन्ति तस्मात् सप्तार्चितः समिधः सप्त दिक्माः सप्त यमे लोकाये चुचरन्ति प्राणा गुहाशयान् निहिताः सप्त सप्ता अतः समुद्रा यज्ञस्य सर्वेऽस्मात् स्यन्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधयो रसाश्च येनेश भूतस्तिष्ठत्यन्तरात्मा वरुणाय नमः विश्वक्सेनाय नमः पुनः पादर्घ्याचमणीयं समर्पयामि विश्वक्सेनाय नमः यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च
स्वस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्री भूनिला समेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाक्यंजकर्मणि प्रतिसरबन्धन देवताराधनं करिष्ये ओम यमर्पयन्ति मनयो हविर्योजोषिडानिर्विधा विराजन्ने तम्मय दोषायस्याननाग्निविपणानि वदन्तु ओम शेषमावाहयामि सहस्रजीर्षमावाहयामि अनन्तमावाहयामि नागराजमावाहयामि रक्षासूत्राधिष्ठान देवताभ्यो नमः शेषाय नमः आसनं समर्पयामि पाद्यं समर्पयामि हर्घ्यं समर्पयामि आचमनीयं समर्पयामि पुष्पाणि समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि ओम स्वस्ति नो मिमीतामश्विना भगः स्वस्ति देव्यदेतर नर्वणाः स्वस्ति पूषा असूरो दधातन स्वस्ति द्यावा पृथिवी सुचेतुना स्वस्तये वायुमप्रभामहे सोमं स्वस्ति भवानस्य यस्पतेः बृहस्पतिं सर्वागणं स्वस्तये स्वस्तया आदित्यासो भवन्तु नः विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये देवामन्त्रभव स्वस्तये स्वस्ति नो रुद्रः पात्तं हासः स्वस्ति मित्रावरुणा स्वस्ति मध्ये रेवते स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अदिते कृधे स्वस्ति बन्धामनोचरेम सूर्यादिन्द्रमथा विव पुनर्दधताज्ञादाजानता सङ्गामेमहि स्वस्त्यजानन्तार्क्षमरिष्टनेमिं महद्भूतं वायसं देवतानाम् असुरग्नमिन्द्रासकं समत्सु बृहद्यशो नावामिवारोहेम अम्भो मुचा माङ्गिरा सङ्गयं च स्वस्त्यात्रेयं मनासा चतार्क्ष्यं प्रजातवानिशरणं प्रबध्ये स्वस्तिशं बाधे स्वभायन्न अस्तु शुभागं शुभाम् रंगदोते चेन्नन्दकोधस्ताद्वासुकिरन्तरे श्वितरे स्त्राः
विघ्नो विघ्नादेशो प्रसादादिन्द्रो भयात् दुःखाद्यमो वर्णो विक्रमात् कुबेरोर्धक्षयाचि सर्वाभ्यमूनाभ्यः सम्यक् सुमनसः सर्वे रक्षन्तु रयिः ककुत्मान् विदधद्विनष्टं रयिमद्विधानम् तस्मै ककुत्रे विकटाय पित्रे नमः स्वस्तिदा विषस्पतिर्वृत्रः विमृधो वसे वृषेन्द्रः पुरजेतु नः स्वस्तिदा भयङ्करः श्रीनिवासस्वामिनः रक्षाबन्धनधारणमुहूर्तः सुमुहूर्तो अस्तु जातस्त्रिया निरीयाय स्त्रियं वयोजऋतृभ्यो दधाति स्त्रियं वसाना अमृतत्वमायन् भवन्ति सत्या सामिधामि दद्रौ श्रिय एवैनं दत्श्रिया मा दधाति सन्ततमृजा वषट्कृत्यं सन्धत्तं सन्धीयते प्रजया पशुभिः य एवं वेद स्वस्तिदा विषस्पतिर्वृत्रः विमृधो वसे वृषेन्द्रः पुरजेतु नः स्वस्तिदा भयङ्करः श्रीदेव्यै नमः रक्षाबन्धनधारणमुहूर्तः सुमुहूर्तो अस्तु मेदिनी देवी वसुंधरा स्यात् वसुधा देवी वासवे ब्रह्मवर्चसः पितॄणां श्रोत्रं विष्णुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरे रसने सत्यायने सीता स्वस्तिदा विषस्पतिर्वृत्रः विमृधो वसे वृषेन्द्रः पुरजेतु नः स्वस्तिदा भयङ्करः भूदेव्यै नमः रक्षाबन्धनधारणमुहूर्तः सुमुहूर्तो अस्तु विष्णुस्त्वां रक्षतु चक्रमूर्ध्वं धनुः पूर्वगं शक्तिर्दक्षिणमपरं गदोति चेन्नन्दकोधस्ताद्वासुकिरन्तरे श्वितरे स्त्राः विघ्नो विघ्नादेशो प्रसादादिन्द्रो भयात् दुःखाद्यमो वर्णो विक्रमात् कुबेरोर्धक्षयाचे सर्वाभ्यः वूणाभ्यः सम्यक् सुमनसः सर्वे रक्षन्तु रक्षाबन्धनधारणमुहूर्तः सुमुहूर्तो अस्तु अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यक्रमणे उपासनाग्नौ अग्निप्रतिष्ठापनं करिष्ये ओम ये तोन्विन्द्रं स्तवाम शुद्धं शुद्धेन साम्ना शुद्धैरुक्थैर् वा वृद्धांशं शुद्ध आशीर्वान् ममक्ते इन्द्रशुद्धो न आगहे शुद्ध शुद्धाभिरुद्भिः शुद्धोर्यं निधार्य शुद्धो ममति सौम्यः इन्द्रशुद्धो हिनोर्यं शुद्धो रत्नानि दाशुदे शुद्धो वृत्राणि जिग्नहे शुद्धो वाजं शिरासदे
दैव्याहोता रावणजन्तपूर्वेरिष्टास्यामधर्मासुमीराः मह्यं यदन्त ममजान हव्याकोति सत्यामनसोमे अस्तु ये नोमानिकाङ्कतमच्चडाः विश्वे देवासो अधिभूतनामे देवेश्वरर्वेरणक्रणोद विश्वे देवास हवीरयद्धं महास्महे प्रतिगामातनोभिर्मारधामत्विषते सोमराजन् जातवेदो भवनस्य रेवजहसञ्जनमसो यज्ञनिष्यते अग्निमश्वत्थादिह व्यवाहकं शिमे गर्भाञ्जनगन्योमयो भू रग्निकृते समिद्धो कृतमस्याग्नम् घृतप्रशस्त्वाजरितो वहन्ति घृतं पिबन् सुखिताचिक्षदेवान् अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रसुवा ब्रह्मजिज्ञानं प्रथमं पुरस्तात् विषीमतसृजो वेनावः सबुद्धया पुपवास्य पिष्टासतश्च यो नमसतस्य भवः ॐ भूब्रह्माणमावाहयामि प्रजापतिमावाहयामि पितामहमावाहयामि हिरण्यगर्भमावाहयामि ब्रह्मणे नमः इदमासनं सोमो धेनुकं सोमो अर्वन्तभासकं सोमो वीरङ्करमञ्जन्तरात् साधन्यं विदत्यकं च भेगं श्रवणं योदरात् वाहयामि ओं भवज्ञाकमावाहयामि भोगं समृद्धमावाहयामि ओं भूर्भवस्वश्चन्द्रमावाहयामि सोमस्य इदमासनं ब्रह्मणे नमः सर्वोपचारान् समर्पयामि सोमाय नमः सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षयिष्यामि प्रोक्ष यज्ञं देवतावर्धयित्मन्नाकस्य पृष्ठेन मानोऽस्तु सप्तर्षीनागं सुकृतां यत्रलोकस्तत्रेमं यज्ञं यजमानं च धीः ओं प्रोक्ष्य सोम प्रोक्षयिष्यामि प्रोक्ष यज्ञं देवतावर्धयित्मन्नाकस्य पृष्ठेन मानोऽस्तु सप्तर्षीनागं सुकृतां यत्रलोकस्तत्रेमं यज्ञं यजमानं च धीः ओं प्रोक्ष्य पवित्रे स्तो वैष्णव्ये स्तो यज्ञये स्तो वाजभूते स्तो विष्णोर्मनसा भूते स्तो यज्ञस्य पावने स्तः परशर्ष पवित्रे स्तो वैष्णव्यो देवसविदप्रसवनात् तच्छिद्रेण पवित्रेण वचो सूर्यस्य रश्मिभिरापो देवीरग्रे पुवो अग्रे गुमोग्रयमं यज्ञं लिखिताग्रे यज्ञपतिन्धत्त युष्मानिन्द्रो वृणीत वृत्रतूर्ये यूयमिन्द्रमवृणीर्थं वृत्रतूर्ये महाविष्णुमावाहयामि सदा विष्णुमावाहयामि व्यापिनारायणमावाहयामि ब्रह्मण्डमप्रणेष्यामि गिरमाणवाचं यच्छा प्रणय यज्ञं देवतावर्धयित्मन्नाकस्य पृष्ठेन मानोऽस्तु सप्तर्षीनागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं गिरमानं च धीः ॐ प्रणया सोमापप्रणेष्यामि गिरमाणवाचं यच्छा प्रणय यज्ञं देवतावर्धयित्मन्नाकस्य पृष्ठेन मानोऽस्तु सप्तर्षीनागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं गिरमानं च धीः ॐ प्रणया प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निशोममावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि इंद्रमावाहयामि वसूनावाहयामि मरुदावाहयामि रुद्रानावाहयामि अपवपस्पृश्य श्रीमहाविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवतसोममावाहयामि उपासनीयज्ञमावाहयामि विश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्ञभागे प्रजापतेर्ष्णोभामि ब्रह्मणेर्ष्णोभामि इन्द्रागिरष्टनोभामि अग्नयेर्ष्णोभामि सोमागिरष्टनोभामि अग्नयेर्ष्टनोभामि सोमागिरष्टनोभामि अग्निशोमाभ्यां दृष्टनोभामि प्रजापतेर्ष्टनोभामि ब्रह्मणेर्ष्टनोभामि इन्द्रागिरष्टनोभामि वसुभ्योर्ष्टनोभामि मरुद्भ्योर्ष्टनोभामि रुद्रेभ्योर्ष्टनोभामि अपवपस्पृश्य श्रीमहाविष्णुवेर्ष्टनोभामि बृहस्पतेर्ष्टनोभामि मित्रागिरष्टनोभामि वरुणागिरष्टनोभामि आदित्येभ्योर्ष्टनोभामि अस्भ्यां पुष्टेर्ष्टनोभामि कक्षागिरष्टनोभामि कक्षदेवता सोमागिरष्टनोभामि औपासनयज्ञागिरष्टनोभामि यज्ञदेवता विश्वेभ्यो देवेभ्योर्ष्टनोभामि सर्वदेवेभ्योर्ष्टनोभामि आद्यं तृप्यधिस्त्रयामि चिरं तृप्यधिस्त्रयामि अग्ने द्योतरसि समिति स्वाहा अमृतमशवारुणमसि अंतरितं वृक्षोऽन्तरिता अनातयः प्रत्यष्टं वृक्ष प्रत्यष्टा अनातयः चित्तपतिस्थापनात् तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः वाक्पतिस्थापनात् तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः देवस्वादिपदापनात् तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः करसम्पूर्णावासमिधो गृहीत्वा मूलाग्राभ्यां कृतं स्पर्शयित्वाभ्यर्च्य अक्षता आज्या चुरुभिः इमामे अग्निष्टगाधेन वसन्त्वेकाच शतञ्च सहस्रञ्च आयतञ्च नियतञ्च प्रयतञ्च अर्पदञ्च न्यर्पदञ्च समुद्रस्य मध्यञ्चान्तस्य परार्तस्य इमामे अग्निष्टगाधेन वसन्ते इन्द्राय नमः अग्नये नमः यमाय नमः ऋतये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः जातवेदसे नमः सहोदते नमः जनाप्रभवे नमः विसर्पणे नमः वैश्वानराय नमः जातवेदसे नमः अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवतविदप्रथमा षष्टिशतसहस्रान्निगितमक्षयमर्पधमानज अयन्त युद्ध आत्मा जातवेदस्ते नेत्यस्ववर्तस्वजेतवर्तगिरास्मान् प्रतिगा पशुभिर्ब्रह्मवर्चनेनान्नाद्येन समेधय स्वाहा वायुव्यादाग्नेयान्तं प्रजापतये स्वाहा नैऋत्यादीशानान्तं इन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निशोमाभ्याग स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इन्द्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अपवपस्पृश्य श्रीमहाविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अस्मिभ्याग स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवता सोमाय स्वाहा उपासनयज्ञाय स्वाहा यज्ञदेवता विश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा द्रव्याभिकार्या ओं भू स्वाहा ओं भव स्वाहा ओं सव स्वाहा ओं भूर्भुवस्सुव स्वाहा अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसमिदप्रासामीः
अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्री भूनिरासमेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाकिञ्चक्रमणे उपासनाग्नो आघारान्ते स्वरमन्त्राक्षरक्रिया दोष प्रायश्चित्तार्थमतो देवाधिष्टमहोमं होष्ये अदितेन मन्यस्व परमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रसुमा ओम अतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः स्वाहा इदं विष्णुर्विचक्रमे त्रेधा नदधेवनं समूढमस्य वागं श्रे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यतगतो व्रतानि पस्पशे इन्द्रस्य गित्यस्सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिमे चक्षुणादर्ग स्वाहा तद्विप्रासो विपण्यमोजाग्रवागं सस्समिन्धरे विष्णोर्यत्र मम पदग् स्वाहा ओं भू स्वाहा ओं भव स्वाहा ओं सुभ स्वाहा ओं भूर्भुवः स्वाहा अदितेन्ममग्रस्ताः अनुमतेन्ममग्रस्ताः सरस्वतेन्ममग्रस्ताः देवसविदः प्रासामीः ओम श्रौतस्मार्तादिकं कर्मणिखिलं येन सूत्रिणं तस्मै समस्तवेदार्थविदे विखनसे नमः। अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्यापरिमितशक्त्या भ्रियमाणस्य महाजलौकस्य मध्ये परिमाणानाम् अनेककोटिब्रह्माण्डानां एकमे पृथिवीव्यप्तेजो वायुव्याकाश अहङ्कारमहदव्यक्ताख्यसप्तावरणीलावृते अस्मिन् महदि ब्रह्माण्डे आधारशक्ति श्रीवराहकूर्मानन्ताष्टदिग्गजोपरि प्रतिष्ठिताम् अतल वितल सुतल तलातल रसातल महातल पातालाख्य सप्तलोकानां ऊर्ध्वभागे
भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानाम् अथो भागे महानालायमानस्य फणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावतपुण्डनीकवामनकुमुदाञ्जनपुष्पदन्त सार्वभौम सुप्रतीकाख्य अष्टदिक्दण्डि शुण्डादण्डोत्तम्भिते अमरावते तेजोपते संयमने रक्षोपते सिन्धुपते गन्धवत्यलकापते यशोपतेत्यष्टदेवपुरी विराजिते इन्द्राग्नियमनिर्तिवर्णवायुकुमेर ईशानाख्य अष्टलोकबालकपरिपालिते लोकालोकाचलपलयते लवणेक्षुसुरासर्पितक्षीरसुद्धोदकाख्य सप्तार्णवपरिवृते जम्भूप्लक्षकुशक्रौञ्च शाकशाल्मलिपुष्पराख्य सप्तद्वीपद्वीपिते माहेन्द्रमलयसख्य अदृक्षद्विन्ध्यवारयात्राख्य सप्तकुलपर्वत विराजिते भारतकिं पुरुषहारीलावृतपत्राश्वकेतुकमालकहिरण्यकर्मणककुरुवर्षाख्य नववर्षाणां मध्ये भरतवर्षे इन्द्रकसेरुताम्रगभस्तिपुण्णाकगन्धर्व सौम्यवर्णभरताख्य नवखण्डानां मध्ये भरतखण्डे मम अनेकजन्मसूजिह जन्म निचायेतत् क्षणपर्यन्तं बाल्ययौवनकौमारवार्थिकेषु रहसि प्रकाशे च आवृत्त अनावृत्त महापातकादि समस्त दुरितक्षयार्धं दश पूर्वेषां दशापरेषां मत्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहित धामातपसंघातकालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तले सूर्यमण्डलपर्यन्तं कृतनासेन वर्षसहस्रावधाने एकैक तिलापकर्षणक्रमेण सर्वरास्यपकर्षण संहितकाले श्रीहरिलोके निवासतीत्यर्थं त्रिगणीकृत अग्निष्टोम अतिरात्राप्तोर्यामधान्तपनवाजपेयपौण्डरीकास्त्वमेधाधि शतकृतपुण्यफलावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्य पदमिति चतुर्विध मोक्षफलसित्यर्थम् हस्य देवदेवस्य भगवतो नारायणस्य श्रियःपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनीलासमेत श्री श्रीनिवासस्वामिनः श्रीविखणोमणीन्द्रमदानसारविर्भृक्वादिभिर्मन्वादिभिर्वसिष्ठादिभिः दिव्यमहर्षिभिः ऋक्तगुह्यधर्मपुराण इतिहासकल्पोक्त सकलफलावाप्यर्थं कन्यादानं करिष्ये। ओम अस्य श्रीमदादिनारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रशार्ङ्गकौमोदकी नन्दकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैखानसभगवतशास्त्रोक्तमार्गेण आङ्गीरसमारहस्पत्य भारद्वाजत्रयारुषेय प्रवरान्वित भारद्वाजगोत्रोद्भवस्य परव्यूहविभव अन्तर्यामि अर्चावताररूपस्य श्रीमहाविष्णोः परब्रह्मणो नप्त्रे आङ्गीरसमारहस्पत्य भारद्वाजत्रयारुषेय प्रवरान्वित भारद्वाजगोत्रोद्भवस्य जगत्कारणभूषस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणोऽख्यादिवशात् उत्पत्ति स्थितिलयकारणभूषस्य श्रीमहाविष्णोः परवासुदेव शर्मणः पौत्राय आङ्गीरसमारहस्पत्य भारद्वाजत्रयारुषेय प्रवरान्वित भारद्वाजगोत्रोद्भवस्य समस्तदेवता निकुटमकुटमणिगण विजृम्भितपादारविन्दस्य श्रीमहाविष्णोः आदिनारायण शर्मणः पुत्राय आङ्गीरसमारहस्पत्य भारद्वाजत्रयारुषेय प्रवरान्वित भारद्वाजगोत्रोद्भवाय भक्तलोकपरिपालनाय किरीटहारकेयूर दिव्याभरणभूषिताय दिव्यपीताम्बरधराय दिव्यमाल्योभिः शोभिताय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्य दिव्याद्भुत नित्ययौवन स्वाभावलावण्य तेजोरत्नाकराय अखिलशाखाध्यायिनो श्रवणनक्षत्रे मकररासौ जाताय श्री श्रीनिवासपरब्रह्मणे वराय ऋग्यजुस्सामाथर्वण सकलवेदाध्यायिनी भार्गवत्स्यमन आप्नवान उर्ववेदलमञ्जारुषेय प्रवरान्वित भार्गवसगोत्रोद्भवीं सर्वालङ्कारवतीं सर्वाङ्गना सम्मोहन संसेवितपादारविन्दां श्रीमहाविष्णोः वक्षस्थलनिवासिनीं अयोनिजां भृगोः सङ्कल्पतनयाम् उत्तरभृगुणी नक्षत्रे कन्यारासौ जातायां श्रीदेवीनाम्नीमिमां कन्यां दास्यामि ऋग्यजुस्सामाधर्मण सकलवेदाध्यायिनीं काश्यप आवत्सारणी ध्रुवत्रयारुषेय प्रवरान्वित काश्यपसगोत्रोद्भवीं सर्वालङ्कारवतीं सर्वाङ्गना सम्मोहन संसेवितपादारविन्दां श्रीमहाविष्णोः अत्यन्तमनोहरीं अत्यन्तसौन्दर्यवतीं बहु श्यामलाङ्गीं कश्यप प्रजापतेः सङ्कल्पतनयां रेवती नक्षत्रे मीनरासौ जातायां श्री भूदेवीनाम्नीमिमां कन्यां दास्यामि कन्यां कनक संपन्नां कनकाभरणैर्युतां दास्यामि विष्णवे तुभ्यं ब्रह्मलोकचिकीर्षया कन्यां सालङ्कृतां साध्वीं सुशीलाय समेतचेत् प्रयतोऽहं प्रयच्छामि धर्मकामार्थसिद्धये विश्वम्भरा सर्वभूता साक्षिण्यः सर्वदेवताः इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानमुहूर्तः सुमुहूर्तो अस्तु।
वेदा अन्वसृज्यन्ता तान् हस्ते कुरुता अथः सीता सावित्री माङ्गल्यं तन्तुनानेन लोकरक्षकहेतवे कंठे बध्नामि सुभगे साजीव शरदः शतम् श्रीदेव्यै नमः माङ्गल्यधारण मुहूर्तः सुमुहूर्तो अस्तु प्रजापतिः सोमगुं राजा नमसृजता तन्त्रयो वेदा अन्वसृज्यन्ता तान् हस्ते कुरुता अथः सीता सावित्री माङ्गल्यं तन्तुनानेन लोकरक्षकहेतवे कंठे बध्नामि सुभगे रक्षध्वं भुवनत्रयम् भूदेव्यै नमः माङ्गल्यधारण मुहूर्तः सुमुहूर्तो अस्तु ततयकुं राजा प्रणोनं यदां यथेजकस्त्री पवित्रमकन्नरोधात् स्वाहा इमं मे व्रणस्तुर्देहमत्याज प्रणया त्वामवस्य राजके स्वाहा तत्त्वायामि ब्रह्मणामन्तमानसदाशास्ति इदमानो हविर्भिः अहेणमानो व्रणेह बोद्धृशकं समान आज प्रमोषि स्वाहा त्वन्नो अग्ने व्रणस्य विद्वान् देवस्य हेणो वजासतिष्ठाः यजुष्टो वह्नितमस्सोषणानो विश्वान् द्वेषागंसि प्रममध्यस्मत् स्वाहा सत्वन्नो अग्ने मम भवते नेतिष्ठो अस्यावशनो व्यष्टो अवचक्ष्मणो वरणकं मृडानो वेहं प्रतीकं सहवो न येति स्वाहा तमग्ने अयास्यासनमनसा हितः अयासन हव्यमोहिते जानो देभेषटक् स्वाहा ॐ भू स्वाहा ॐ भव स्वाहा भोगं सव स्वाहा ॐ भूर्भुवस्सुव स्वाहा अतिथेन्वमग्स्ताः अनुमतेन्वमग्स्ताः सरस्वतेन्वमग्स्ताः देवसविदप्रासावीः अस्य देवदेवस्य भगवतो नारायणस्य सखपदे पुरुषोत्तमस्य श्री भूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यकर्मणे उपासनाग्नौ लाजहोमं होष्ये अदितेन मन्यस्व हनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदः प्रसुवा इमान् लाजानामित्यभिघार्या ॐ इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनां तदग्निर्नमन्यतां यन्नार्युबभ्रूतेऽग्नौ लाजाना भवन्ति दीर्घायुरस्तु मे पतिरेधन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषो दोषधीना कुम्रसेनोत्पद्यन्यस्य शुष्मेणोधस्ताममृताकुम् अने विश्वावुदत्वया वयं धारावुदन्या इव अतिगाहे महित्विषः ॐ
इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च सम्पन्नां तदग्निर्नुमन्यताम् यन्नार्युबभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा उदायुषास्त्वायुषो दोषधीनागुं रसेनोत्पज्जन्यस्य शुष्मेणोधस्ताममृतागुम् अने विश्वावुतत्वया वयन्धारावुतन्या इव अतिगाहे महिद्विषः इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च सम्वननां तदग्निरनुमन्यताम् यन्नार्युबभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा ओं भूस्वाहा ओं भवस्वाहा ओं सुभस्वाहा ओं भूर्भुवस्सुभस्वाहा अदितेन्वमग्रस्ताः हनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसविदप्रासामीः श्रीनिवासस्वामिनः वैवाहिक महोत्सवाकिन्यकर्मणे उपासनाग्नौ सर्वप्रायश्चित्तार्थमतो देवादशत्वैष्णवहोमं होष्ये अदितेन मन्यस्व हनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रसुवा ओं अतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः स्वाहा इदं विष्णुर्विचक्रमे त्रेधानदधेवनं समूढमस्य वागुं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यतगितो व्रतानि पुष्पशे इन्द्रस्य यत्यस्सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवे विचक्षुरादरग् स्वाहा तद्विप्रासो विमन्यमो जाग्रवागं सस्यमिन्धरे विष्णोर्यत्परमं पदग् स्वाहा ओं भूस्वाहा ओं भवस्वाहा ओं सुभस्वाहा ओं भूर्भुवस्सुभस्वाहा अदितेन्वमग्रस्ताः हनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसविदप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिक महोत्सवाकिन्यकर्मणि औपासनाग्नौ क्रमसात्पुण्यार्थम् उपरिष्टादन्तहोमं होष्ये अदितेन मन्यस्व हनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रसुवा ओं यतस्य कर्मणोऽतिरेकं यत्वान्योनमिहाकरम् अग्निश्चस्विष्टकृतान् सर्वग्रस्विष्टकुं करोतु स्वाहा अग्नये स्विष्टकृते होताहुतीनां कामानागं समर्थयित्रे स्वाहा अग्नये स्वाहा अग्नये नादाय स्वाहा अग्नये नपतये स्वाहा प्रजापतये स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यो स्वाहा सर्वाभ्यो देवताभ्यो स्वाहा सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टं देवतमस्मै स्वाहा अग्नये स्विष्टकृते स्वाहा वास्तुपते नमो वास्तुपतये स्वाहा यन्म आत्मनो मिन्दाभूदग्निस्तत्पुनरः आर्जातवेदाविदर्शनि स्वाहा पुनरग्निश्चक्षुर्धातुरिन्द्रो बृहस्पतिः पुनर्मे अस्मिनाजपञ्चक्षरादत्तमक्षो स्वाहा इष्टेभ्य स्वाहा वचरनिष्टेभ्य स्वाहा भेषदुन्दृष्ट्यै स्वाहा स्कृत्यै स्वाहा दौराध्यै स्वाहा देवीभ्य स्वाहा तनूभ्य स्वाहा अर्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा येधोऽस्येधिषीमहि स्वाहा समिदशतेजोषितेजोमयधेहि स्वाहा यमस्य धीमहि मृत्योर्मे बाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मे बाहि स्वाहा सोमस्य धीमहि चित्तं मे बाहि स्वाहा वायोर्धीमहि प्राणान्मे बाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मे बाहि स्वाहा सप्तदे अग्ने समित सप्तदिक्वा सप्तऋषयः सप्तधाम प्रयाणि सप्तहोत्रा सप्तधात्मा यजन्ति सप्तयो निरापनत्वा कृतेन स्वाहा तथान विद्वान् नष्टभृतेन पूर्णमाहुतिञ्जुहोमि मनसा प्रजापतये स्वाहा अग्निर्भक्तं वेद भक्तं ज्योर्भक्तं पृथ्वी भक्तं वोषधि वनस्पतिगन्धर्वाप्सरसश्चैव भक्तं अग्निर्जेनं वेद जेनं ज्योर्जेनं पृथ्वी जीर्णं वोषाद्धि वनस्पतिगन्धर्वाप्सरसश्चैव जीर्णं समन्दाम्बरिर्हविषा घृतेन समादित्यैर्वसुभिः सम्मरुद्भिः समिन्द्रेण विश्वेभिर्देवेभिरङ्क्ताम् दिव्यं नभो गच्छतु यत्स्वाहा आद्यशेषम् इन्द्राय जहोमि स्वाहा अग्निस्तृप्यदो वेदस्तृप्यदो ज्योस्तृप्यदो पृथिवीतृप्यते ब्रह्माद्यास्तृप्यन्ताम् वोषधि वनस्पतिगन्धर्वाप्सरसश्चैव तृप्यन्ताम् मे दक्षिणपितृपितामहः प्रपितामहाश्चाक्षय्यमस्तृप्यन्ताम् अदितेन्वमग्रस्ताः नमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसविदप्रासामीः आवाहन देवताभ्यो नमः यदा सुखं यदा स्थानं प्रवेशयामि पवित्रं मे भूयात् स्वाहा मे भूयात् स्वाहा सर्वमसि सर्वं मे भूयात् स्वाहा अक्षतमक्षत्येजुहोमि अक्षतमसि मामे ज्येष्ठाः वरशिष्टाकवरेष्ठो क्रमवचो अपावधीन् त्वेषं वचो अपावधीक स्वाहा ऊर्ध्वं यज्ञं लिखितं माजीक्वर्धमत्र रमेधामश्वन् पृथिव्या दिवो वा विष्णुवतमा पृथिव्या स्वाहा पश्चिमतः परिधिमपनया दक्षिणतः परिधिमपनया उत्तरतः परिधिमपनया पश्चिमतो विष्णोः सदनमसि दक्षिणतो विष्णोः सदनमसि उत्तरतो विष्णोः सदनमसि प्राच्यां विष्णोः सदनमसि सर्वानन्यान् प्रथमोक्त्या ग्रन्थीन् विस्तृत्यार्भिप्रोक्ष्य आप्यायन्तामिति जुहोति आप्यायन्तामापवोषधयो मरुतां पृषतयस्थितिमं गच्छततो न वृष्टिमेरय स्वाहा शुद्ध्यन्तान् देवसदनं शुद्ध्यन्तान् देवसदनम्
भूतिस्मादेर्लभते नित्यगं सर्वयज्ञकृतं भवेत् अग्निमार्तयो भूतिः आदित्यः सोमो नमः त्रयायुषं जमदग्ने कश्यपस्य त्रयायुषं यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषम् दीर्घायुत्वाय बलाय सिताय सितं च वर्चसे त्रयायुषम् आपोहिष्टामयो भवस्तानमूर्जे दधादनाम हेरणाय रक्षसे यो वस्यवतमोरसस्तस्य भार्गदेहनः वसुतिर्ममातरः तस्मा आरङ्गमाममो यस्य क्षया जजन्वधा आपो जनयथा चनः यत्ते अग्ने तेजस्ते नाहं तेजस्मि भूयासं यत्ते अग्ने वर्चस्ते नाहं वर्चस्मि भूयासं यत्ते अग्ने हरस्ते नाहं हरस्मि भूयासमय मेधामय प्रजामय यज्ञस्तेजो दधातमय मेधामय प्रजामय इन्द्रियन्द्रियं दधातमय मेधामय प्रजामय सूर्यो भ्राजो दधात् मन्त्रहीनं क्रियाहीनं भक्तिहीनं हुदासनाय कृन्तमयादेव परिपूर्णं तदस्ते प्रायश्चित्तानि शेषानि होमकर्मात्मकानि मयि तानि शेषावशेषाणां कृष्णान् स्मरणं ब्रह्मकायेन वाचा मनसेन्द्रियेण वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि ब्रह्मणे नमः सोमाय नमः पुनः पात्रघ्याचमणीं समर्पयामि ब्रह्मणे नमः सोमाय नमः यदासकं यदास्थानं प्रवेशयामि गुडोपहारं निवेदयामि आज्योपहारं निवेदयामि अग्निपुरुषाय नमः सर्वोपचारान् समर्पयामि भगवत्समारोपणं सर्वं श्री श्रीनिवासार्पणमस्तु यज्ञेश्वराय नमः यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च सर्वं श्री भूनीला समेत श्रीनिवासार्पणमस्तु सर्वं श्रीकृष्णार्पणमस्तु
తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు.